श्री वादिराज आचार्यकृत एकी भाव स्तोत्रम्। एकी भावं गतैव मया यः स्वयं कर्मबन्धो घोरं दुःखं भवगतो दुर्निवारः करोति। तस्याप्यस्य त्वयि जिनवरे भक्तिरुन्मुक्तये चिज्जेतुं शक्यो भवति न तया कोपरस्तापहेतुः। ज्योतिरूपं दुरितनिवह ध्वान्तवेध्वंसहेतुं त्वामे बाहुर्जिनवरचिरं तत्त्वविद्याभियुक्तः। चेतोवासे भवसि च मम स्फारमोद्भासमान् तस्मिन्नहं हः कथमिव तमो वस्तुतो वस्तुमिष्टे। आनन्दाश्रुस्नपितवदनं गद्गदं चाभिजल्पन् यश्चाये त्वयि दृढमनः स्तोत्रमन्त्रैर्भवन्तम्। तस्याभ्यस्तादपि च सुचिरं देहवल्मीकमध्यान् निष्कास्यन्ते विविधविषमव्याधयः काद्रवेयाः। प्रागेवेह त्रिदिवभवनादेश्यता भव्यपुण्यात् पृथ्वीचक्रं कनकमयतां देवनिन्ये त्वयेदम्। ध्यानद्वारं मम रुचिकरं स्वान्तगेहं प्रविष्टस्तत्किं चित्रं जिनवपुरिदं यत्सुवर्णीकरोषि। लोकस्यैकस्त्वमसि भगवन् निर्निमित्तेन बन्धुस्त्वय्येवासौ सकलविषया शक्तिरप्रत्यनीका। भक्तिस्फीतां चिरमधिवसन्मामिकां चित्तशय्यां मय्युत्पन्नं कथमिव ततः क्लेशयूथं सहेथः। जन्माटव्यां कथमपि मया देवदीर्घं भ्रमित्वा प्राप्तैवेयं कवनयकथा स्फारपीयूषवापि। तस्या मध्ये हिमकरहिमव्यूह शीते नितान्तं निर्मग्नं मां न जहति कथं दुःखदावोपतापः। पादन्यासादपि च पुनतो यात्रया ते त्रिलोकीं हेमाभासो भवति सुरभिः श्रीनिवासश्च पद्मः। सर्वाङ्गेण स्पृशति भगवन्स्त्वय्यशेषं मनो मे श्रेयः किं तत् स्वयमहरहर्यन्न मामभ्युपैति। पश्यन्तं तद्वचनममृतं भक्तिपात्र्यापिबन्तं कर्मारण्यात् पुरुषमसमानन्दधाम प्रविष्टं। त्वां दुर्वारस्मरमदहरं त्वत्प्रसादैकभूमिं क्रूराकाराः कथमिव रुजा कण्टका निर्लुठन्ति। पाषाणात्मा तदितरसमः केवलं रत्नमूर्तिर्मानस्तम्भो भवति च परस्तादृशो रत्नवर्गः। दृष्टिप्राप्तो हरति स कथं मानरोगं नराणां प्रत्यासक्तिर्यदि न भवतस्तस्य तच्छक्तिहेतुः। हृद्यः प्राप्तो मरुदपि भवन् मूर्तिशैलोपवाही सद्यः पुंसां निरवधिरुजा धूलिबन्धं धुनोति। ध्यानाहूतो हृदयकमलं यस्य तु त्वं प्रविष्टस्तस्याशक्यः क इह भुवने देवलोकोपकारः। जानासि त्वं मम भवभवे यच्च यादृक् च दुःखं
जातं यस्य स्मरणमपि मे शस्त्रवन्निष्पिनष्टि त्वं सर्वेशः सकृप इति च त्वामुपेतोऽस्मि भक्त्या यत्कर्तव्यं यदिह विषये देव एव प्रमाणम् प्रापद्दैवं तव नुतिपदैर्जीवकेनोपदिष्टैः पापाचारी मरणसमये सारमेयोऽपि सौख्यम् कः सन्देहो यदुपलभते वासवश्रीप्रभुत्वम् जल्पञ्जाप्यैर्मणिभिर्मलैस्त्वन्नमस्कारचक्रम् शुद्धे ज्ञाने शुचिनिचरिते सत्यपि त्वय्यनीचा भक्तिर्नो चेदनवधि सुखावञ्चिका कुञ्चिकेयम् शक्योद्घाटं भवति कथं मुक्तिकामस्य पुंसो मुक्तिद्वारं परिदृढ महामोहमुद्राकवाटम् प्रच्छन्नः खल्वयमघमये रन्धकारैः समन्तात् पन्थामुक्तेः स्फुटितपदः क्लेशगर्तैरगाधैः तत्कस्तेन व्रजति सुखतो देवतत्वावभासी यद्यग्रेग्रे न भवति भवद्भारतीरत्नदीपः आत्मज्योतिर्निधिरनवधिर्द्रष्टुरानन्दहेतुः कर्मक्षोणीपटलपिहितो यो न वाप्यः परेषाम् हस्ते कुर्वन्त्यनति चिरतस्तं भवद्भक्तिभाजः स्तोत्रैर्बन्धः प्रकृतिपुरुषोद्गामधात्रीखनित्रैः प्रत्युत्पन्ना नयहिमगिरेरायता चामृताब्धैः या देवत्वत्पदकमलयोः सङ्गता भक्तिगङ्गा चेतस्तस्यां मम रुचिवशादाप्लुतं क्षालिताः कल्माषं यद्भवति किमियं देव सन्देहभूमिः प्रादुर्भूतस्थिरपदयो सुखत्वामनुध्यायतो मे त्वय्येवाह स इति मतिरुत्पद्यते निर्विकल्पा मिथ्यैवेयं तदपि तनुते तृप्तिमभ्रेषरूपाम् दोषात्मानोऽप्यभिमतफलास्त्वत्प्रसादाद्भवन्ति मिथ्यावादं मलमपनुदन् सप्तभङ्गीतरङ्गैर्वागम्भोधिर्भुवनमखिलं देवपर्येति यस्ते तस्यावृत्तिं सपदि विबुधाश्चैतसैवाचलेन व्यातन्वन्तः शुचिरमृता सेवया तृप्नुवन्ति आहार्येभ्यः स्पृहयति परं यः स्वभावाद्रदद्यः शस्त्रग्राही भवति सततं वैरिणा यश्च शक्यः सर्वाङ्गेषु त्वमसि सुभगस्त्वं न शक्यः परेषां तत्किं भूषा वसनकुसुमैः किं च शस्त्रैरुदस्त्रैः इन्द्रः सेवां तव सुकुरुतां किं तया श्लाघनं ते तस्यैवेयं भवलयकरी श्लाघ्यतामातनोति त्वं निस्तारी जननजलधे सिद्धिकान्तापतिस्त्वं त्वं लोकानां प्रभुरिति तव श्लाघ्यते स्तोत्रमित्थम् वृत्तिर्वाचामपरसदृशी न त्वमन्येन तुल्यः स्तुत्युद्गाराः कथमिव ततस्त्वय्यमीनः क्रमन्ते मयिवं भुवंस्तदपि भगवन् भक्तिपीयूषपुष्टास्
ते भव्यानामभिमतफलाः पारिजाता भवन्ति। कोपावेशो न तव क्वापि देवप्रसादो व्याप्तं चेतस्तव हि परमोपेक्षयैवानपेक्षम्। आज्ञावश्यं तदपि भुवनं सन्निधिर्वैरहारी क्वैवं भूतं भुवनतिलकप्राभवं त्वत्परेषु। देवस्तोतुं त्रिदिवगणिका मण्डली गीतकीर्तिं स्तोतुर्ति त्वां सकलविषयज्ञानमूर्तिर्जनो यः। तस्य क्षेमं न पदमटतो जातु जोऽूर्तिपन्थास्तत्त्वग्रन्थस्मरणविषये नैषमो मूर्तिमर्त्यः। चित्ते कुर्वन्निरवधिसुखज्ञानदग्वीर्यरूपम् देवत्वां यः समयनियमादादरेण स्तवीति। श्रेयो मार्गं स खलु सुकृती तावता पूरयित्वा कल्याणानां भवति विषयः पञ्चधा पञ्चितानाम्। भक्ति प्रव्वमहेन्द्र पूजित पद त्वत्कीर्तने क्षमः सूक्ष्मज्ञानदृशोऽपि संयमभृतः केहन्त मन्दावयम्। अस्माभिस्तवनच्छलेन तु परस्त्वय्यादरस्तन्यते स्वात्मादीनः सुखैषिणां स खलु नः कल्याणकल्पद्रुमः। वादिराजमनुषाब्दिकलोको वादिराजमनुतार्किकसिंहः वादिराजमनुकाव्यकृतस्ते वादिराजमनुभव्यसहायः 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 इति एकीभावस्तोत्रम्।